तस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं पीनवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतमं देवं भक्ताभीष्टप्रदायकम् नानारत्नसमायुक्तं कुण्डलादिविराजितं द्वात्रिंशल्लक्षणोपीतं स्वर्णपीठविराजितं 30,000,000,बीजसंयुक्तं द्वादशावर्तिप्रतिष्ठितं पद्मासनस्थितं देवं षट्कोणमण्डलमध्यगम् चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयकरं हस्तौ हृदि स्तौ सुकृताञ्जलिं हंसमन्त्रप्रवक्तारं सर्वजीवनियामकं प्रभञ्जनशब्दवाच्येन सर्वदुर्मतभञ्जकम् सर्वदाभीष्टदातारं सतां वै दृढमहवे अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परम् अक्षादिप्राणहन्तारं लङ्कादहनतत्परम् लक्ष्मणप्राणदातारं सर्ववानरयूतपं किङ्करा सर्वदेवाद्यः जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते नानादेशगतैः सत्तैः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चकाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु पुत्रार्थे लभते पुत्रं यशोर्थे लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनम् सर्वदा मास्तु सन्देहौ हरिः साक्षी जगत्पतिः यः करोति यत्र सन्देहं स याति नरकं ध्रुवम् यन्त्रोद्धारकस्तोत्रं षोडशश्लोकसंयुतं श्रवणं कीर्तनं वा सर्वपापैः प्रमुच्यते इति श्री व्यासराजकृत यन्त्रोद्धारक हनुमत्स्तोत्रं सम्पूर्णम्।
श्रीपदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं पीनवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतमं देवं भक्ताभीष्टप्रदायकम् नानारत्नसमायुक्तं कुण्डलादिविराजितं द्वात्रिंशल्लक्षणोपीतं स्वर्णपीठविराजितं 30,000,000,बीजसंयुक्तं द्वादशावर्तिप्रतिष्ठितं पद्मासनस्थितं देवं षट्कोणमण्डलमध्यगम् चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयकरं हस्तौ हृदि स्तौ सुकृताञ्जलिं हंसमन्त्रप्रवक्तारं सर्वजीवनियामकं प्रभञ्जनशब्दवाच्येन सर्वदुर्मतभञ्जकम् सर्वदाभीष्टदातारं सतां वै दृढमहवे अञ्जनागर्भशम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परम् अक्षादिप्राणहन्तारं लङ्कादहनतत्परम् लक्ष्मणप्राणदातारं सर्ववानरयूतपं किङ्करा सर्वदेवाद्यः जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते नानादेशगतैः सत्तैः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चकाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु पुत्रार्थे लभते पुत्रं यशोर्थे लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनम् सर्वदा मास्तु सन्देहौ हरिः साक्षी जगत्पतिः यः करोति यत्र सन्देहं स याति नरकं ध्रुवम् यन्त्रोद्धारकस्तोत्रं षोडशश्लोकसंयुतं श्रवणं कीर्तनं वा सर्वपापैः प्रमुच्यते इति श्री व्यासराजकृत यन्त्रोद्धारक हनुमत्स्तोत्रं सम्पूर्णम्।
नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं पीनवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतमं देवं भक्ताभीष्टप्रदायकम् नानारत्नसमायुक्तं कुण्डलादिविराजितं द्वात्रिंशल्लक्षणोपीतं स्वर्णपीठविराजितं 30,000,000,बीजसंयुक्तं द्वादशावर्तिप्रतिष्ठितं पद्मासनस्थितं देवं षट्कोणमण्डलमध्यगम् चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयकरं हस्तौ हृदि स्तौ सुकृताञ्जलिं हंसमन्त्रप्रवक्तारं सर्वजीवनियामकं प्रभञ्जनशब्दवाच्येन सर्वदुर्मतभञ्जकम् सर्वदाभीष्टदातारं सतां वै दृढमहवे अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परम् अक्षादिप्राणहन्तारं लङ्कादहनतत्परम् लक्ष्मणप्राणदातारं सर्ववानरयूतपं किङ्करा सर्वदेवाद्यः जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते नानादेशगतैः सत्तैः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चकाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु पुत्रार्थे लभते पुत्रं यशोर्थे लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनम् सर्वदा मास्तु सन्देहौ हरिः साक्षी जगत्पतिः यः करोति यत्र सन्देहं स याति नरकं ध्रुवम् यन्त्रोद्धारकस्तोत्रं षोडशश्लोकसंयुतं श्रवणं कीर्तनं वा सर्वपापैः प्रमुच्यते इति श्री
व्यासराजकृत यन्त्रोद्धारक हनुमत्स्तोत्रं सम्पूर्णम्। नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं पीनवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतमं देवं भक्ताभीष्टप्रदायकम्। नानारत्नसमायुक्तं कुण्डलादिविराजितं द्वात्रिंशल्लक्षणोपीतं स्वर्णपीठविराजितं 30,000,000,बीजसंयुक्तं द्वादशावर्तिप्रतिष्ठितं पद्मासनस्थितं देवं षट्कोणमण्डलमध्यगम्। चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयकरं हस्तौ हृदि स्तौ सुकृताञ्जलिं हंसमन्त्रप्रवक्तारं सर्वजीवनियामकं प्रभञ्जनशब्दवाच्येन सर्वदुर्मतभञ्जकम्। सर्वदाभीष्टदातारं सतां वै दृढमहवे अञ्जनागर्भशम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परम् अक्षादिप्राणहन्तारं लङ्कादहनतत्परम्। लक्ष्मणप्राणदातारं सर्ववानरयूतपं किङ्करा सर्वदेवाद्यः जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते नानादेशगतै सत्तिः सेव्यमानं नृपोत्तमै धूपदीपादिनैवेद्यैः पञ्चकाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः। त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनम्। सर्वदा मास्तु सन्देहौ हरिः साक्षी जगत्पतिः यः करोति यत्र सन्देहं स याति नरकं ध्रुवम्।
इति श्री व्यासराजकृत यन्त्रोद्धारक हनुमत्स्तोत्रम् सम्पूर्णम्। नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं पीनवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतमं देवं भक्ताभीष्टप्रदायकम्। नानारत्नसमायुक्तं कुण्डलादिविराजितं द्वात्रिंशल्लक्षणोपीतं स्वर्णपीठविराजितं 30,000,000,बीजसंयुक्तं द्वादशावर्तिप्रतिष्ठितं पद्मासनस्थितं देवं षट्कोणमण्डलमध्यगम्। चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयकरं हस्तौ हृदि स्तौ सुकृताञ्जलिं हंसमन्त्रप्रवक्तारं सर्वजीवनियामकं प्रभञ्जनशब्दवाच्येन सर्वदुर्मतभञ्जकम्। सर्वदाभीष्टदातारं सतां वै दृढमहवे अञ्जनागर्भशम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परम् अक्षादिप्राणहन्तारं लङ्कादहनतत्परम्। लक्ष्मणप्राणदातारं सर्ववानरयूतपं किङ्करा सर्वदेवाद्यः जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते नानादेशगतै सत्तिः सेव्यमानं नृपोत्तमै धूपदीपादिनैवेद्यैः पञ्चकाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः। त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनम्। सर्वदा मास्तु सन्देहौ हरिः साक्षी जगत्पतिः यः करोति यत्र सन्देहं स याति नरकं ध्रुवम्।
च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं पीनवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतमं देवं भक्ताभीष्टप्रदायकम् नानारत्नसमायुक्तं कुण्डलादिविराजितं द्वात्रिंशल्लक्षणोपीतं स्वर्णपीठविराजितं 30,000,000,बीजसंयुक्तं द्वादशावर्तिप्रतिष्ठितं पद्मासनस्थितं देवं षट्कोणमण्डलमध्यगम् चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयकरं हस्तौ हृदि स्तौ सुकृताञ्जलिं हंसमन्त्रप्रवक्तारं सर्वजीवनियामकं प्रभञ्जनशब्दवाच्येन सर्वदुर्मतभञ्जकम् सर्वदाभीष्टदातारं सतां वै दृढमहवे अञ्जनागर्भशम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परम् अक्षादिप्राणहन्तारं लङ्कादहनतत्परम् लक्ष्मणप्राणदातारं सर्ववानरयूतपं किङ्करा सर्वदेवाद्यः जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते नानादेशगतैः सत्तैः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चकाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु पुत्रार्थे लभते पुत्रं यशोर्थे लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनम् सर्वदा मास्तु सन्देहौ हरिः साक्षी जगत्पतिः यः करोति यत्र सन्देहं स याति नरकं ध्रुवम् यन्त्रोद्धारकस्तोत्रं षोडशश्लोकसंयुतं श्रवणं कीर्तनं वा सर्वपापैः प्रमुच्यते इति श्री व्यासराजकृत यन्त्रोद्धारक हनुमत्स्तोत्रं सम्पूर्णम्।